ॐ श्री गणेशाय नमः। अथ श्री एकाक्षर गणपति कवचम्। नमस्तस्मै गणेशाय सर्वविघ्न विनाशिने कार्यारम्भेषु सर्वेषु पूजितो यः सुरैरपि। पार्वत्युवाच भगवान् देवदेवेशा लोकानुग्रहकारकः। इदानीं श्रोतुमिच्छामि कवचम् यत्प्रकाशितम्। एकाक्षरस्य मन्त्रस्य त्वया प्रीतेन चेतसा वदेतद्विधिवद्देव यदिति वल्लभास्म्यहम्। ईश्वर उवाच शृणु देवी प्रवक्ष्यामि नाख्येयमपि ते ध्रुवम्। एकाक्षरस्य मन्त्रस्य कवचम् सर्वकामदम्। यस्य स्मरणमात्रेण न विघ्नाः प्रभवन्ति। त्रिकालमेककालम् वा ये पठन्ति सदा नराः तेषाम् क्वापि भयम् नास्ति सङ्ग्रामे सङ्कटे गिरौ। भूतवेतालदक्षोभिर्ग्रहैश्चापि न बाध्यते। इदम् कवचमज्ञात्वा यो जपेत् गणनायकम् न च सिद्धिमवाप्नोति मूढो वर्षशतैरपि। अघोरो मे यथा मन्त्रो मन्त्राणामुत्तमोत्तमः। यदेदम् कवचम् देवी दुर्लभम् भुवि मानवैः। गोपनीयाम् प्रयत्नेन नाज्येयम् यस्य कस्यचित्। तौ प्रेत्या महेशानि कवचम् कथते भूतम्। एकाक्षरस्य मन्त्रस्य गणकश्चर्षिरीरितः। त्रिष्टुप्छन्दसो विघ्नेशो देवता प्रकीर्तिता। गम् बीजाम् शक्तिरोङ्कारः सर्वकामार्थसिद्धये। सर्वविघ्नविनाशाय विनियोगस्तु कीर्तितः। गणेशो मे शिरः पातु भालम् पातु गजाननः। नेत्रे गणपतिः पातु गजकर्णश्रुतिम् मम। कपोलो गणनाथस्तु घ्राणाम् गन्धर्वपूजितः। मुखम् मे सुमुखः पातु चिबुकम् गिरिजासुतः। जिह्वाम् पातु गणक्रीडो दन्तान् लक्षदुर्मुखः। वाचाम् विनायकः पातु कष्टम् पातु महोत्कटः। स्कन्धो पातु गजस्कन्धो बाहु मे विघ्ननाशनः। हस्तो रक्षतु हेरम्बो वक्षः पातु महाबलः। हृदयम् मे गणपतिरुदरम् मे महोदरः। नाभिगम्भीरहृदयः पृष्ठम् पातु सुरप्रियः। कटिम् मे विकटः पातु गुह्यम् मे गुहिपूजितः। उरु मे पातु कौमारम् जानुनी च गणाधिपः। जङ्घे गजप्रदः पातु गुल्फो मे धूर्जटिप्रियः। चरणो दुर्जयः पातुर्साङ्गम् गणनायकः। आमोदो मेऽग्रतः पातु प्रमोदः पातु पृष्ठितः। दक्षिणे पातु सिद्धीशो वामे विघ्नधरार्चितः। प्राचाम् रक्षतु मानित्याम् चिन्तामणिविनायकः। आग्नेयाम् वक्रतुण्डो मे दक्षिणस्यामुमाश्रुतः। नैऋत्याम् सर्वविघ्नेशः पातु नित्यम् गणेश्वरः। प्रतीचाम् सिद्धिदः पातु वायव्याम् गजकर्णकः। कौवेर्याम् सर्वसिद्धीशः ईशान्यामीशनन्दनः। ऊर्ध्वम् विनायकः पातु अधो मूषकवाहनः। दिवा गोक्षीरधवलः पातु नित्यम् गजाननः। रात्रौ पातु गणक्रीडः सन्ध्यो सुरवन्दितः। पाशाङ्कुशाभयकरः सर्वतः पातु माम् सदा। ग्रहभूतपिशाचेभ्यः पातु नित्यम् गजाननः। सत्त्वम् रजस्तमो वाचम् बुद्धिम् ज्ञानम् स्मृतिम् दयाम्। धर्मचतुर्विधम् लक्ष्मीम् लज्जाम् कीर्तिम् कुलम् वपुः। धनम् धान्यम् गृहम् दारान् पौत्रान् सखीस्तथा।
एकदन्तोऽवतु श्रीमान् सर्वतः शङ्करात्मजः सिद्धिदां कीर्तिदां देवी पठेन्नियतः शुचिः एककालं द्विकालं वापि भक्तिमान् न तश्च दुर्लभं किञ्चित् त्रिषु लोकेषु विद्यते सर्वपापि विनिर्मुक्तो जायते भुवि मानवः यं यं कामयते नित्यं सुदुर्लभमनोरथम् तं तं प्राप्नोति सकलं षण्मासान्नात्र संशयः मोहनस्तम्भनाकर्षा मारणोच्चाटनं वशम् स्मरणादेव जायन्ते नात्र कार्या विचारणा सर्वविघ्नहरं देवं ग्रहपीडा निवारणम् सर्वशत्रुक्षयकरं सर्वापत्ति निवारणम् धृत्वेदं कवचं देवी यो जपेन्मन्त्रमुत्तमम् न वाच्यते स विघ्नौघ्नैः कदाचिदपि कुत्रचित् भूर्जे लिखित्वा विधिर्वद्धार्येद्यो नरः शुचिः एकबाहु शिरः कण्ठे पूजयित्वा गणाधिपम् एकाक्षरमन्त्रस्य कवचं देवी दुर्लभम् यो धारयेन् महेशानि न विघ्नैरभिभूयते गणेशहृदयं नाम कवचं सर्वसिद्धिदम् पठेद्वापि तस्य सिद्धिः करे स्थिता न प्रकाशं महेशानि कवचं यत्र कुत्रचित् दातव्यं भक्तियुक्ताय गुरुदेव पराय च नमस्तस्मै गणेशाय सर्वविघ्नविनाशिने कार्यारम्भेषु सर्वेषु पूजितो यः सुरैरपि पार्वत्युवाच भगवान् देवदेवेशा लोकानुग्रहकारकः इदानीं श्रोतुमिच्छामि कवचं यत्प्रकाशितम् एकाक्षरस्य मन्त्रस्य त्वया प्रीतेन चेतसा वदेतद्विधिवद्देव यदि ते वल्लभास्म्यहम् ईश्वर उवाच शृणु देवी प्रवक्ष्यामि नाख्येयमपि ते ध्रुवम् एकाक्षरस्य मन्त्रस्य कवचं सर्वकामदम् यस्य स्मरणमात्रेण न विघ्नाः प्रभवन्ति त्रिकालमेककालं वा ये पठन्ति सदा नराः तेषां क्वापि भयं नास्ति संग्रामे संकटे गिरौ भूतवेतालरक्षोभिर्ग्रहैश्चापि न बाध्यते इदं कवचमज्ञात्वा यो जपेत् गणनायकम् न च सिद्धिमवाप्नोति मूढो वर्षशतैरपि अघोरो मे यथा मन्त्रो मन्त्राणामुत्तमोत्तमः यदेदं कवचं देवी दुर्लभं भुवि मानवैः गोपनीयां प्रयत्नेन नाज्येयं यस्य कस्यचित् तौ प्रेत्या महेशानि कवचं कथते भूतम् एकाक्षरस्य मन्त्रस्य गणकश्चर्षिरीरितः त्रिष्टुप्छन्दसो विघ्नेशो देवता प्रकीर्तिता गं बीजां शक्तिरोङ्कारः सर्वकामार्थसिद्धये सर्वविघ्नविनाशाय विनियोगस्तु कीर्तितः गणेशो मे शिरः पातु भालं पातु गजाननः नेत्रे गणपतिः पातु गजकर्णश्रुतिं मम कपोलो गणनाथस्तु घ्राणां गन्धर्वपूजितः मुखं मे सुमुखः पातु चिबुकां गिरिजासुतः जिह्वां पातु गणक्रीडो दन्तान् लक्षदुर्मुखः वाचां विनायकः पातु कष्टां पातु महोत्कटः स्कन्धो पातु गजस्कन्धो बाहु मे विघ्ननाशनः हस्तो रक्षतु हेरम्बो वक्षः पातु महाबलः हृदयं मे गणपतिरुदरं मे महोदरः नाभिगम्भीरहृदयः पृष्ठं पातु सुरप्रियः कटिं मे विकटः पातु गुह्यं मे गुहिपूजितः
उरु मे पातु कौमारं जानुनी च गणाधिपः जङ्घे गजप्रदः पातु गुल्फो मे धूर्जटिप्रियः चरणो दुर्जयः पातुर्साङ्गं गणनायकः आमोदो मेऽग्रतः पातु प्रमोदः पातु पृष्ठितः दक्षिणे पातु सिद्धीशो वामे विघ्नधरार्चितः प्राचां रक्षतु मां नित्यं चिन्तामणिविनायकः आग्नेयां वक्रतुण्डो मे दक्षिणस्यामुमाश्रुतः नैऋत्यां सर्वविघ्नेशः पातु नित्यं गणेश्वरः प्रतीचां सिद्धिदः पातु वायव्यां गजकर्णकः कौवेर्यां सर्वसिद्धीशः ईशान्यामीशनन्दनः ऊर्ध्वं विनायकः पातु अधो मूषकवाहनः दिवा गोक्षीरधवलः पातु नित्यं गजाननः रात्रौ पातु गणक्रीडः सन्ध्यो सुरवन्दितः पाशाङ्कुशाभयकरः सर्वतः पातु मां सदा ग्रहभूतपिशाचेभ्यः पातु नित्यं गजाननः सत्त्वं रजस्तमो वाचं बुद्धिं ज्ञानं स्मृतिं दयां धर्मचतुर्विधं लक्ष्मीं लज्जां कीर्तिं कुलं वपुः धनं धान्यं गृहं दारान् पौत्रान् सखीस्तथा एकदन्तो वतु श्रीमान् सर्वतः शङ्करात्मजः सिद्धिदं कीर्तिदं देवी पठेन्नियतः शुचिः एककालं द्विकालं वापि भक्तिमान् न तश्च दुर्लभं किञ्चित् त्रिषु लोकेषु विद्यते सर्वपापि विनिर्मुक्तो जायते भुवि मानवः यं यं कामयते नित्यं सुदुर्लभमनोरथं तं तं प्राप्नोति सकलं षण्मासान्नात्र संशयः मोहनस्तम्भनाकर्षा मारणोच्चाटनं वशम् स्मरणादेव जायन्ते नात्र कार्या विचारणा सर्वविघ्नहरं देवं ग्रहपीडानिवारणम् सर्वशत्रुक्षयकरं सर्वापत्तिनिवारणम् धृत्वेदं कवचं देवी यो जपेन्मन्त्रमुत्तमम् न वाच्यते स विघ्नौघैः कदाचिदपि कुत्रचित् भूर्जे लिखित्वा विधिर्वद्धार्येद्यो नरः शुचिः एकबाहु शिरः कण्ठे पूजयित्वा गणाधिपम् एकाक्षरमन्त्रस्य कवचं देवी दुर्लभम् यो धारयेन् महेशानि न विघ्नैरभिभूयते गणेशहृदयं नाम कवचं सर्वसिद्धिदम् पठेद्वापि तस्य सिद्धिः करे स्थिता न प्रकाशं महेशानि कवचं यत्र कुत्रचित् दातव्यं भक्तियुक्ताय गुरुदेव पराय च नमस्तस्मै गणेशाय सर्वविघ्नविनाशिने कार्यारम्भेषु सर्वेषु पूजितो यः सुरैरपि पार्वत्युवाच भगवान् देवदेवेशा लोकानुग्रहकारकः इदानीं श्रोतुमिच्छामि कवचं यत्प्रकाशितम् एकाक्षरस्य मन्त्रस्य त्वया प्रीतेन चेतसा वदे तद्विधिवद्देव यदि ते वल्लभास्म्यहम् ईश्वर उवाच शृणु देवी प्रवक्ष्यामि नाख्येयमपि ते ध्रुवम् एकाक्षरस्य मन्त्रस्य कवचं सर्वकामदम् यस्य स्मरणमात्रेण न विघ्नाः प्रभवन्ति त्रिकालमेककालं वा ये पठन्ति सदा नराः तेषां क्वापि भयं नास्ति संग्रामे संकटे गिरौ भूतवेतालदक्षोभिर्ग्रहैश्चापि न बाध्यते इदं कवचमज्ञात्वा यो जपेत् गणनायकम् न च सिद्धिमवाप्नोति मूढो वर्षशतैरपि अघोरो मे यथा मन्त्रो मन्त्राणामुत्तमोत्तमः
यथेदं कवचं देवी दुर्लभं भुवि मानवैः गोपनीयां प्रयत्नेन नाज्येयं यस्य कस्यचित् तौ प्रेत्या महेशानि कवचं कथते भूतम् एकाक्षरस्य मन्त्रस्य गणकश्चर्षिरीरितः त्रिष्टुप्छन्दसो विघ्नेशो देवता प्रकीर्तिता गं बीजां शक्तिरोङ्कारः सर्वकामार्थसिद्धये सर्वविघ्नविनाशाय विनियोगस्तु कीर्तितः गणेशो मे शिरः पातु भालं पातु गजाननः नेत्रे गणपतिः पातु गजकर्णश्रुतिं मम कपोलो गणनाथस्तु घ्राणां गन्धर्वपूजितः मुखं मे सुमुखः पातु चिबुकं गिरिजासुतः जिह्वां पातु गणक्रीडो दन्तान् लक्षदुर्मुखः वाचं विनायकः पातु कष्टं पातु महोत्कटः स्कन्धो पातु गजस्कन्धो बाहु मे विघ्ननाशनः हस्तौ रक्षतु हेरम्बो वक्षः पातु महाबलः हृदयं मे गणपतिरुदरं मे महोदरः नाभिगम्भीरहृदयः पृष्ठं पातु सुरप्रियः कटिं मे विकटः पातु गुह्यं मे गुहिपूजितः उरु मे पातु कौमारं जानुनी च गणाधिपः जङ्घे गजप्रदः पातु गुल्फो मे धूर्जटिप्रियः चरणो दुर्जयः पातुर्साङ्गं गणनायकः आमोदो मेऽग्रतः पातु प्रमोदः पातु पृष्ठितः दक्षिणे पातु सिद्धिशो वामे विघ्नधरार्चितः प्राचां रक्षतु मानित्यं चिन्तामणिविनायकः आग्नेयां वक्रतुण्डो मे दक्षिणस्यामुमाश्रुतः नैऋत्यां सर्वविघ्नेशः पातु नित्यं गणेश्वरः प्रतीचां सिद्धिदः पातु वायव्यां गजकर्णकः कौवेर्यां सर्वसिद्धीशः ईशान्यामीशनन्दनः ऊर्ध्वं विनायकः पातु अधो मूषकवाहनः दिवा गोक्षीरधवलः पातु नित्यं गजाननः रात्रौ पातु गणक्रीडः सन्ध्यो सुरवन्दितः पाशाङ्कुशाभयकरः सर्वतः पातु मां सदा ग्रहभूतपिशाचेभ्यः पातु नित्यं गजाननः सत्त्वं रजस्तमो वाचं बुद्धिं ज्ञानं स्मृतिं दयां धर्मचतुर्विधं लक्ष्मीं लज्जां कीर्तिं कुलं वपुः धनं धान्यं गृहं दारान् पौत्रान् सखीस्तथा एकदन्तो वतु श्रीमान् सर्वतः शङ्करात्मजः सिद्धिदं कीर्तिदं देवी पठेन्नियतः शुचिः एककालं द्विकालं वापि भक्तिमान् न तस्य दुर्लभं किञ्चित् त्रिषु लोकेषु विद्यते सर्वपापविनिर्मुक्तो जायते भुवि मानवः यं यं कामयते नित्यं सुदुर्लभमनोरथम् तं तं प्राप्नोति सकलं षण्मासान्नात्र संशयः मोहनस्तम्भनाकर्षमारणोच्चाटनं वशम् स्मरणादेव जायन्ते नात्र कार्या विचारणा सर्वविघ्नहरं देवं ग्रहपीडा निवारणम् सर्वशत्रुक्षयकरं सर्वापत्तिनिवारणम् धृत्वेदं कवचं देवी यो जपेन्मन्त्रमुत्तमम् न वाच्यते स विघ्नौघ्नैः कदाचिदपि कुत्रचित् भूर्जे लिखित्वा विधिर्वद्धार्येद्यो नरः शुचिः एकबाहो शिरः कण्ठे पूजयित्वा गणाधिपम् एकाक्षरमन्त्रस्य कवचं देवी दुर्लभम् यो धारयेन् महेशानि न विघ्नैरभिभूयते गणेशहृदयं नाम कवचं सर्वसिद्धिदम्
पठेद्वापि तस्य सिद्धिः करे स्थिता। न प्रकाशं महेशानि कवचं यत्र कुत्रचित् दातव्यं भक्तियुक्ताय गुरुदेव पराय च। नमस्तस्मै गणेशाय सर्वविघ्नविनाशिने कार्यारम्भेषु सर्वेषु पूजितो यः सुरैरपि। पार्वत्युवाच भगवान् देवदेवेशा लोकानुग्रहकारकः इदानीं श्रोतुमिच्छामि कवचं यत्प्रकाशितम् एकाक्षरस्य मन्त्रस्य त्वया प्रीतेन चेतसा वदेतद्विधिवद्देव यदिति वल्लभास्म्यहम्। ईश्वर उवाच शृणु देवी प्रवक्ष्यामि नाख्येयमपि ते ध्रुवम् एकाक्षरस्य मन्त्रस्य कवचं सर्वकामदम् यस्य स्मरणमात्रेण न विघ्नाः प्रभवन्ति। त्रिकालमेककालं वा ये पठन्ति सदा नराः तेषां क्वापि भयं नास्ति संग्रामे संकटे गिरौ। भूतवेतालरक्षोभिर्ग्रहैश्चापि न बाध्यते इदं कवचमज्ञात्वा यो जपेत् गणनायकम् न च सिद्धिमवाप्नोति मूढो वर्षशतैरपि। अघोरो मे यथा मन्त्रो मन्त्राणामुत्तमोत्तमः यदेदं कवचं देवी दुर्लभं भुवि मानवैः। गोपनीयां प्रयत्नेन नाज्येयं यस्य कस्यचित् तौ प्रेत्या महेशानि कवचं कथति भूतम्। एकाक्षरस्य मन्त्रस्य गणकश्चर्षिरीरितः त्रिष्टुप्छन्दसो विघ्नेशो देवता प्रकीर्तिता। गं बीजां शक्तिरोङ्कारः सर्वकामार्थसिद्धये सर्वविघ्नविनाशाय विनियोगस्तु कीर्तितः। गणेशो मे शिरः पातु भालं पातु गजाननः नेत्रे गणपतिः पातु गजकर्णश्रुतिं मम। कपोलो गणनाथस्तु घ्राणां गन्धर्वपूजितः मुखं मे सुमुखः पातु चिबुकं गिरिजासुतः। जिह्वां पातु गणक्रीडो दन्तान् लक्षदुर्मुखः वाचं विनायकः पातु कष्टं पातु महोत्कटः। स्कन्धो पातु गजस्कन्धो बाहु मे विघ्ननाशनः। हस्तो रक्षतु हेरम्बो वक्षः पातु महाबलः। हृदयं मे गणपतिरुदरं मे महोदरः। नाभिगम्भीरहृदयः पृष्ठं पातु सुरप्रियः। कटिं मे विकटः पातु गुह्यं मे गुहिपूजितः। उरु मे पातु कौमारं जानुनी च गणाधिपः। जङ्घे गजप्रदः पातु गुल्फो मे धूर्जटिप्रियः। चरणो दुर्जयः पातुर्साङ्गं गणनायकः। आमोदो मेऽग्रतः पातु प्रमोदः पातु पृष्ठितः। दक्षिणे पातु सिद्धीशो वामे विघ्नधरार्चितः। प्राचां रक्षतु मानित्यां चिन्तामणिविनायकः। आग्नेयां वक्रतुण्डो मे दक्षिणस्यामुमाश्रुतः। नैऋत्यां सर्वविघ्नेशः पातु नित्यं गणेश्वरः। प्रतीचां सिद्धिदः पातु वायव्यां गजकर्णकः। कौवेर्यां सर्वसिद्धीशः ईशान्यामीशनन्दनः। ऊर्ध्वं विनायकः पातु अधो मूषकवाहनः। दिवा गोक्षीरधवलः पातु नित्यं गजाननः। रात्रौ पातु गणक्रीडः सन्ध्यो सुरवन्दितः। पाशाङ्कुशाभयकरः सर्वतः पातु मां सदा। ग्रहभूतपिशाचेभ्यः पातु नित्यं गजाननः। सत्त्वं रजस्तमो वाचं बुद्धिं ज्ञानं स्मृतिं दयां। धर्मचतुर्विधं लक्ष्मीं लज्जां कीर्तिं कुलं वपुः। धनं धान्यं गृहं दारान् पौत्रान् सखीस्तथा।
एकदन्तोऽवतु श्रीमान् सर्वतः शङ्करात्मजः सिद्धिदां कीर्तिदां देवी पठेन्नियतः शुचिः एककालं द्विकालं वापि भक्तिमान् न तश्च दुर्लभं किञ्चित् त्रिषु लोकेषु विद्यते सर्वपापि विनिर्मुक्तो जायते भुवि मानवः यं यं कामयते नित्यं सुदुर्लभमनोरथम् तां तां प्राप्नोति सकलं षण्मासान्नात्र संशयः मोहनस्तम्भनाकर्षा मारणोच्चाटनं वशम् स्मरणादेव जायन्ते नात्र कार्या विचारणा सर्वविघ्नहरं देवं ग्रहपीडा निवारणम् सर्वशत्रुक्षयकरं सर्वापत्ति निवारणम् धृत्वेदं कवचं देवी यो जपेन्मन्त्रमुत्तमम् न वाच्यते स विघ्नौघ्नैः कदाचिदपि कुत्रचित् भूर्जे लिखित्वा विधिर्वद्धार्येद्यो नरः शुचिः एकबाहो शिरः कण्ठे पूजयित्वा गणाधिपम् एकाक्षरमन्त्रस्य कवचं देवी दुर्लभम् यो धारयेन् महेशानि न विघ्नैरभिभूयते गणेशहृदयं नाम कवचं सर्वसिद्धिदम् पठेद्वापि तस्य सिद्धिः करे स्थिता न प्रकाशं महेशानि कवचं यत्र कुत्रचित् दातव्यं भक्तियुक्ताय गुरुदेव पराय च नमस्तस्मै गणेशाय सर्वविघ्नविनाशिने कार्यारम्भेषु सर्वेषु पूजितो यः सुरैरपि पार्वत्युवाच भगवान् देवदेवेशा लोकानुग्रहकारकः इदानीं श्रोतुमिच्छामि कवचं यत्प्रकाशितम् एकाक्षरस्य मन्त्रस्य त्वया प्रीतेन चेतसा वदेतद्विधिवद्देव यदि ते वल्लभास्म्यहम् ईश्वर उवाच शृणु देवी प्रवक्ष्यामि नाख्येयमपि ते ध्रुवम् एकाक्षरस्य मन्त्रस्य कवचं सर्वकामदम् यस्य स्मरणमात्रेण न विघ्नाः प्रभवन्ति त्रिकालमेककालं वा ये पठन्ति सदा नराः तेषां क्वापि भयं नास्ति संग्रामे संकटे गिरौ भूतवेतालरक्षोभिर्ग्रहैश्चापि न बाध्यते इदं कवचमज्ञात्वा यो जपेत् गणनायकम् न च सिद्धिमवाप्नोति मूढो वर्षशतैरपि अघोरो मे यथा मन्त्रो मन्त्राणामुत्तमोत्तमः यदेदं कवचं देवी दुर्लभं भुवि मानवैः गोपनीयां प्रयत्नेन नाज्येयं यस्य कस्यचित् तौ प्रेत्या महेशानि कवचं कथते भूतम् एकाक्षरस्य मन्त्रस्य गणकश्चर्षिरीरितः त्रिष्टुप्छन्दसु विघ्नेशो देवता प्रकीर्तिता गं बीजां शक्तिरोङ्कारः सर्वकामार्थसिद्धये सर्वविघ्नविनाशाय विनियोगस्तु कीर्तितः गणेशो मे शिरः पातु भालं पातु गजाननः नेत्रे गणपतिः पातु गजकर्णश्रुतिं मम कपोलो गणनाथस्तु घ्राणां गन्धर्वपूजितः मुखं मे सुमुखः पातु चिबुकां गिरिजासुतः जिह्वां पातु गणक्रीडो दन्तान् लक्षदुर्मुखः वाचं विनायकः पातु कष्टं पातु महोत्कटः स्कन्धो पातु गजस्कन्धो बाहु मे विघ्ननाशनः हस्तौ रक्षतु हेरम्बो वक्षः पातु महाबलः हृदयं मे गणपतिरुदरं मे महोदरः नाभिगम्भीरहृदयः पृष्ठं पातु सुरप्रियः कटिं मे विकटः पातु गुह्यं मे गुहिपूजितः
उरु मे पातु कौमारं जानुनी च गणाधिपः जङ्घे गजप्रदः पातु गुल्फो मे धूर्जटिप्रियः चरणो दुर्जयः पातुर्साङ्गं गणनायकः आमोदो मेऽग्रतः पातु प्रमोदः पातु पृष्ठितः दक्षिणे पातु सिद्धीशो वामे विघ्नधरार्चितः प्राचां रक्षतु मां नित्यं चिन्तामणिविनायकः आग्नेयां वक्रतुण्डो मे दक्षिणस्यामुमाश्रुतः नैऋत्यां सर्वविघ्नेशः पातु नित्यं गणेश्वरः प्रतीचां सिद्धिदः पातु वायव्यां गजकर्णकः कौवेर्यां सर्वसिद्धीशः ईशान्यामीशनन्दनः ऊर्ध्वं विनायकः पातु अधो मूषकवाहनः दिवा गोक्षीरधवलः पातु नित्यं गजाननः रात्रौ पातु गणक्रीडः सन्ध्यो सुरवन्दितः पाशाङ्कुशाभयकरः सर्वतः पातु मां सदा ग्रहभूतपिशाचेभ्यः पातु नित्यं गजाननः सत्त्वं रजस्तमो वाचं बुद्धिं ज्ञानं स्मृतिं दयां धर्मचतुर्विधं लक्ष्मीं लज्जां कीर्तिं कुलं वपुः धनं धान्यं गृहं दारान् पौत्रान् सखीस्तथा एकदन्तोऽवतु श्रीमान् सर्वतः शङ्करात्मजः सिद्धिदं कीर्तिदं देवी पठेन्नियतः शुचिः एककालं द्विकालं वापि भक्तिमान् न तश्च दुर्लभं किञ्चित् त्रिषु लोकेषु विद्यते सर्वपापि विनिर्मुक्तो जायते भुवि मानवः यं यं कामयते नित्यं सुदुर्लभमनोरथम् तं तं प्राप्नोति सकलं षण्मासान्नात्र संशयः मोहनस्तम्भनाकर्षमारणोच्चाटनं वशम् स्मरणादेव जायन्ते नात्र कार्या विचारणा सर्वविघ्नहरं देवं ग्रहपीडानिवारणम् सर्वशत्रुक्षयकरं सर्वापत्तिनिवारणम् धृत्वेदं कवचं देवी यो जपेन्मन्त्रमुत्तमम् न वाच्यते स विघ्नौघ्नैः कदाचिदपि कुत्रचित् भूर्जे लिखित्वा विधिर्वद्धार्येद्यो नरः शुचिः एकबाहु शिरः कण्ठे पूजयित्वा गणाधिपम् एकाक्षरमन्त्रस्य कवचं देवी दुर्लभम् यो धारयेन् महेशानि न विघ्नैरभिभूयते गणेशहृदयं नाम कवचं सर्वसिद्धिदम् पठेद्वापि तस्य सिद्धिः करे स्थिता न प्रकाशं महेशानि कवचं यत्र कुत्रचित् दातव्यं भक्तियुक्ताय गुरुदेव पराय च।